इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। जम्मूकश्मीरे अद्य द्वितीयचरणस्य विधानसभा निर्वाचने 5 पर्यन्तं 54% मतदानं जातम्। हरियाणा विधानसभा निर्वाचनाय प्रचाराभियानं सजवं प्रवर्तते। प्रधानमन्त्री तथा भाजपा दलस्य वरिष्ठः नेता नरेन्द्र मोदी अद्य सोनीपतस्य गोहानायां जनाशीर्वाद सभां सम्बोधितवान्। प्रधानमन्त्री नरेन्द्र मोदी 10 वर्षाणां मेक इन इंडिया इत्यस्य उपक्रमस्य सम्पन्नतायाः प्रशंसां कृतवान्। उपराष्ट्रपति जगदीप धनखडः अद्य उत्तरप्रदेशस्य ग्रेटर नोएडायाम् उत्तरप्रदेश अन्ताराष्ट्रिय व्यापार प्रदर्शिन्याः द्वितीय संस्करणस्य उद्घाटनं कृतवान्। भारतीय ऋतुविज्ञान विभागेन आगामि शनिवासरपर्यन्तं कोंकणक्षेत्रेषु गोवायां मध्य महाराष्ट्रे गुजराते मध्यप्रदेशे च अतोऽपि अतिवृष्टि सञ्चेतना प्रख्यापिता अस्ति। अपि च बैडमिण्टन क्रीडायां भारतस्य किदाम्बी श्रीकान्तः इस्राएल देशस्य डैनियल डुपोवेंको इत्यमुं पुरुष एकल क्रीडायां पराजितवान्। अथ वार्ताः विस्तरेण। जम्मूकश्मीरे अद्य द्वितीयचरणस्य विधानसभा निर्वाचने 5 पर्यन्तं 54% मतदानं जातम्। केन्द्रशासित प्रदेशस्य 6 मण्डलेषु 26 विधानसभा खण्डेषु सर्वेषु 2,500,300 मतदानकेन्द्रेषु कठिन सुरक्षा व्यवस्थानां मध्ये मतदानं प्रातः 7 वादने आरब्धम्। अस्मिन् चरणे 1,40,200 अभ्यर्थीनां भाग्यस्य निर्णयं प्रायः 1,26 लाख मतदातारः करिष्यन्ति। हरियाणा विधानसभा निर्वाचनाय प्रचाराभियानं सजवं प्रवर्तते। प्रधानमन्त्री तथा भाजपा दलस्य वरिष्ठः नेता नरेन्द्र मोदी अद्य सोनीपतस्य गोहानायां 22 विधानसभा क्षेत्राणां दलस्य अभ्यर्थिनः पक्षे जनाशीर्वाद सभां सम्बोधितवान्। अस्मिन् अवसरे श्रीमोदी एनडीए सर्वकारेण समारब्धस्य मेक इन इंडिया उपक्रमस्य लाभान् प्रकाशितवान्। मेक इन इंडिया के 10 सालों ने भी इसमें बड़ी भूमिका निभाई है। हम मोबाइल फोन से लेकर लड़ाकू विमान और विमान वाहक पोत तक अब भारत में बना रहे हैं। बीते 3 साल में ही मैन्युफैक्चरिंग से जुड़े सेक्टर में लाखों नए रोजगार बने हैं। आज भारत में बनी चीजें हम उन देशों को भी बेच रहे हैं जहां से पहले हम मंगाया करते थे। प्रधानमन्त्री अवदत् यत् हरियाणा भाजपा सर्वकारस्य कार्यकाले उद्योग कृषि इत्यादिषु क्षेत्रेषु हरियाणा राज्येण शीर्ष राज्येषु स्वस्थानं संरक्षितम् अस्ति। सः अवदत् यत् राज्ये भाजपायाः समर्थनं प्रतिदिनं वर्धमानम् अस्ति। कुरुक्षेत्रे भाजपायाः वरिष्ठः नेता तथा केन्द्रीय मन्त्री नितिन गडकरी सभां सम्बोधितवान्। भारतीय राष्ट्रिय लोकदलेन अद्य पूर्व उपप्रधानमन्त्री चौधरी देवीलाल वर्यस्य जयन्त्यवसरे जिन्द मण्डलस्य जुलानायां जननायक सम्मान इति पथप्रदर्शिन्याः आयोजनं कृतम्। बहुजन समाज पार्टीति दलस्य प्रमुखा मायावती शिरोमणि अकाली दलस्य च प्रमुखः सुखबीर बादलः अपि INLD नेतृभिः सह सभां सम्बोधयिष्यन्ति। आम आदमी पार्टीति दलस्य राष्ट्रिय संयोजकः अरविन्द केजरीवालः अपि अद्य मेहम इत्यत्र जनसभां सम्बोधयिष्यति। 90 सदस्यानां हरियाणा विधानसभायाः मतदानं अक्टोबर 5 दिनाङ्के भविष्यति। मतदानस्य मतगणना अक्टोबर 8 दिनाङ्के भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी 10 वर्षाणां मेक इन इंडिया इत्यस्य उपक्रमस्य सम्पन्नतायाः प्रशंसां कृतवान्। सामाजिक सञ्जालीय सन्देशे श्रीमोदी महोदयेन बोधितं यत् मेक इन इंडिया इति राष्ट्रं विनिर्माण नवाचार शक्तिकेन्द्रे परिणमयितुं समस्त भारतीयानां सामूहिक संकल्पं दर्शयति। सर्वकारस्य प्रतिबद्धतां सः उक्तवान् यत् तस्य सर्वकारः सर्वैः सम्भवैः उपायैः मेक इन इंडिया इत्यस्य प्रोत्साहनं करोति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। उपराष्ट्रपतिः जगदीप धनखडः अद्य उत्तरप्रदेशस्य ग्रेटर नोएडायाम् उत्तरप्रदेश अन्ताराष्ट्रिय व्यापार प्रदर्शिन्याः द्वितीय संस्करणस्य उद्घाटनं कृतवान्। उद्घाटनसत्रं सम्बोधयन् श्री धनखड महोदयः उत्तरप्रदेशे सूक्ष्म लघु मध्यम उद्यम क्षेत्रस्य विकासस्य प्रशंसाम् अकरोत्। Our digitization and technological penetration is turning out to be a global model for emulation. A decade of Make in India initiative has yielded significant results. Following successes in agriculture and services, India is now poised for manufacturing growth. State governments, UP being in the lead, are competing to attract investments by improving business conditions. कार्यक्रमस्य उद्घाटन समारोहे केन्द्रीय सूक्ष्म लघु मध्यम उद्यम मन्त्री जीतन राम मांझी उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः चापि उपस्थितौ आस्ताम्। मन्त्री जीतन राम मांझी स्वसम्बोधने देशे सूक्ष्म लघु मध्यम उद्यम क्षेत्रस्य कृते क्रियमाणानां कार्याणां विषये उक्तवान्। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अवदत् यत् राज्यस्य प्रायः 96 लक्षं यावत् सूक्ष्म लघु मध्यम उद्यमाः देशस्य आर्थिक वृद्धौ महत्वपूर्णं योगदानं ददति। सः अवदत् यत् उत्तरप्रदेशः देशस्य विकासस्य विकास अभियन्त्रम् अस्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी, गृहमन्त्री श्री अमित शाहः एवं रक्षामन्त्री श्री राजनाथ सिंहः च अद्य पण्डित दीनदयाल उपाध्यायवर्यस्य जयन्त्यवसरे श्रद्धाकुसुमान् समर्पितवन्तः। सामाजिक सञ्जालीय सन्देशे प्रधानमन्त्रिणा कथितं यत् महान् राष्ट्रवादी चिन्तकेन प्रवर्तितायाः अन्त्योदयस्य अवधारणा विकसितस्य भारतस्य सङ्कल्पं प्राप्तुम् अमूल्यं भूमिकां निर्वहति। एशिया शक्ति सूचकाङ्के जापानदेशम् अतिक्रम्य भारतं तृतीयं शक्तिशाली राष्ट्रम् अभवत्। ऐषमे एशिया शक्ति सूचकाङ्क प्रतिवेदने सूचितं यत् कोविड उत्तरस्य प्रबल आर्थिक वृद्ध्या भारतस्य आर्थिक क्षमता 4.2 वर्धिता अस्ति। प्रतिवेदने इदमपि प्रकाशितं यत् भारतेन अन्येषु सर्वेषु संसाधनमापेषु विशेषतः भविष्य संसाधनेषु उत्तमं प्रदर्शनं कृतं, यत्र तस्य परिणामः 8.2 इति अंकैः वर्धितः। केन्द्रीय वाणिज्य उद्योग मन्त्री पीयूष गोयलः उक्तवान् यत् भारतम् ऑस्ट्रेलिया च व्यापक आर्थिक सहकार सन्धि माध्यमेन आर्थिक सहकार व्यापार सहयोगस्य सुदृढीकरणाय कार्यं कुर्वतः। गोयलः उक्तवान् यत् अनेन उभयपक्षेषु विपणि प्रवेशः सुलभायितः तथा च द्वयोः राष्ट्रयोः मध्ये व्यापारे महती वृद्धिः अभवत्। अद्य एडिलेड नगरे संयुक्त पत्रकार सम्मेलनं सम्बोधयन् गोयल महोदयः ऑस्ट्रेलिया देशस्य सिडनी नगरे व्यापार प्रवर्धनार्थं कार्यालयानां स्थापनायाः घोषणां कृतवान्। कार्यालये इन्वेस्ट इंडिया, नेशनल इंडस्ट्रियल कॉरिडोर डेवलपमेंट कॉर्पोरेशन लिमिटेड, एक्सपोर्ट क्रेडिट गारंटी कॉर्पोरेशन ऑफ इंडिया लिमिटेड इत्यादीनां संस्थानां प्रतिनिधयः भविष्यन्ति। सः वदति यत् एते कार्यालयाः निवेशकानां व्यापारिणां च मध्ये सेतुरूपेण कार्यं करिष्यन्ति। गोयल महोदयेन मेक इन इंडिया इत्यस्य कार्यक्रमस्य सफलतायाः विषये अपि प्रकाशितम्। सः वदति यत् एषः कार्यक्रमः अद्वितीय सफलतां प्राप्नोत् यत् स्टार्टअप इत्यमुं प्रोत्साहयति, भारते विनिर्माणस्य प्रवर्धनं च करोति। भारतीय ऋतुविज्ञान विभागेन आगामि शनिवासरपर्यन्तं कोंकणक्षेत्रेषु गोवायां, मध्य महाराष्ट्रे, गुजराते, मध्यप्रदेशे च अतोऽपि अतिवृष्टि सञ्चेतना प्रख्यापिता अस्ति। अपि च अद्य समुद्रीतटीय प्रदेशेषु मध्यकर्णाटके, विदर्भायां च अतिवृष्टिपरा सञ्चेतना अनुमानिता। बैडमिंटन क्रीडायां भारतस्य किदाम्बी श्रीकान्तः इस्राएल देशस्य डैनियल डुबोवेंको इत्यमुं पुरुष एकलक्रीडायां पराजितवान् इति वार्ताः।